नारायणीयं दशकं 4 श्लोकं 3 तारम् अन्तरम् अनुचिन्त्य तारम् अन्तरम् अनुचिन्त्य तारम् अन्तरम् अनुचिन्त्य तारमन्तरमनुचिन्त्य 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 सन्ततं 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 तारमन्तरमनुचिन्त्य सन्ततं तारमन्तरमनुचिन्त्य सन्ततं तारमन्तरमनुचिन्त्य सन्ततं प्राणवायुम् अभियम्य प्राणवायु अभियम्य प्राणवायुम् अभियम्य प्राणवायुमभियम्य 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 निर्मलाः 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 प्राणवायुमभियम्य निर्मलाः प्राणवायुमभियम्य निर्मलाः प्राणवायुमभियम्य निर्मलाः तारमन्तरमनुचिन्त्य सन्ततं तारमन्तरमनुचिन्त्य सन्ततं तारमन्तरमनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः प्राणवायुमभियम्य निर्मलाः प्राणवायुमभियम्य निर्मलाः तारमन्तरमनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः तारमन्तरमनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः तारमन्तरमनुचिन्त्य सन्ततं प्राणवायुमभिरम्य निर्मलाः इन्द्रियाणि विषयात् इन्द्रियाणि विषयात् इन्द्रियाणि विषयात् अथ अपहृत्य अथ अपहृत्य अथ अपहृत्य अथापहृत्य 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 आस्महे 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 इन्द्रियाणि विषयात् इन्द्रियाणि विषयादथापहृत् इन्द्रियाणि विषयादथापहृत् इन्द्रियाणि विषयादथापहृत् यास्महे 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 भवत् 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 उपासन उन्मुखाः उपासन उन्मुखाः उपासन उन्मुखाः उपासनोन्मुखाः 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 यास्महे भवदुपासनोन्मुखाः यास्महे भवदुपासनोन्मुखाः यास्महे भवदुपासनोन्मुखाः इन्द्रियाणि विषयादथापहृत् इन्द्रियाणि विषयादथापहृत् इन्द्रियाणि विषयादथापहृत् यास्महे भवदुपासनोन्मुखाः यास्महे भवदुपासनोन्मुखाः यास्महे भवदुपासनोन्मुखाः इन्द्रियाणि विषयादथापहृत् यास्महे भवदुपासनोन्मुखाः इन्द्रियाणि विषयादथापहृत् यास्महे भवदुपासनोन्मुखाः इन्द्रियाणि विषयादथापहृत् यास्महे भवदुपासनोन्मुखाः तारमन्तरमनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः तारमन्तरमनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः तारमन्तरमनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत् यास्महे भवदुपासनोन्मुखाः इन्द्रियाणि विषयादथापहृत् यास्महे भवदुपासनोन्मुखाः इन्द्रियाणि विषयादथापहृत् यास्महे भवदुपासनोन्मुखाः तारमन्तरमनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत् यास्महे भवदुपासनोन्मुखाः तारमन्तरमनुचिन्त्य सन्ततं
ప్రాణవాయుమభియమ్య నిర్మలాః ఇంద్రియాణి విషయాదథాపహృత్ యాస్మహే భవదుపాసనోన్ముఖాః తారమంతరమనుచింత్య సంతతం ప్రాణవాయురభియమ్య నిర్మలాః ఇంద్రియాణి విషయాదథాపహృత్ యాస్మహే భవదుపాసనోన్ముఖాః తారమంతరమనుచింత్య సంతతం ప్రాణవాయుమభియమ్య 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 నిర్మలాః ఇంద్రియాణి విషయాదథాపహృత్ యాస్మహే భవదోపాసనోన్ముఖాః తారమంతరమనుచింత్య సంతతం ప్రాణవాయుమభియమ్య నిర్మలాః ఇంద్రియాణి విషయాదథాపహృత్ యాస్మహే భవదుపాసనోన్ముఖాః